आलस्यं लेजिनेस् आलस्यं मनुष्यस्य महान् दोषः अस्ति। उद्यम एफर्ट और हार्डवर्क उद्यमेन कार्यं सिद्ध्यति। शरीरस्थः रिसैडिंग इन द बॉडी आलस्य शरीरस्थः रिपुः अस्ति। मनुष्याणां of human beings आलस्यं मनुष्याणां शत्रुः अस्ति। त्यजति gives up or abandons बुद्धिमान् आलस्यं त्यजति। कार्यं वर्क आलस्यात् कार्यं न सिद्ध्यति। महान् ग्रेट आलस्य महान् रिपुः अस्ति। सफलता सक्सेस् उद्यमेन सफलता लभ्यते। सिद्ध्यति is achieved उद्यमेन सर्वं सिद्ध्यति।